ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಇವತ್ತು ಶೀತಲಾ ಅಷ್ಟಮಿ ಮತ್ತು ಈ ದಿನದಂದು ವಜ್ರಯೋಗ ಮತ್ತು ಸಿದ್ಧಿಯೋಗಗಳ ಸಂಯೋಗವಾಗಿದೆ. ಹಾಗಾಗಿ ಇಂದು ನಾವು ಸಾಕ್ಷಾತ್ ಶಿವದೇವರೇ ಹೇಳಿದ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಶೀತಲಾ ತಾಯಿಯ ಅದ್ಭುತ ಹಾಗೂ ದುರ್ಲಭ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರವನ್ನು ಇಂದು 3 ಹೊತ್ತು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಆದಷ್ಟು ಹೆಚ್ಚು ಬಾರಿ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಧನಸಿದ್ಧಿಯಾಗುತ್ತದೆ, ಘೋರ ಕಷ್ಟ ಮತ್ತು ಭಯದಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ, ಇಚ್ಛಿತ ಫಲಗಳು ದೊರೆಯುತ್ತವೆ, ಮಕ್ಕಳ ಜೀವನ ಸುಖಮಯವಾಗಿರುತ್ತದೆ, ಯಾವ ರೋಗದಲ್ಲಿ ಉರಿ ಇರುತ್ತದೆಯೋ ಆ ಉರಿಯು ಕಡಿಮೆಯಾಗುತ್ತದೆ, ನಾಯಕತ್ವದ ಗುಣ ಬರುತ್ತದೆ, ಗೆಲುವು ದೊರೆಯುತ್ತದೆ ಮತ್ತು ಸಂತೋಷ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಇಂದಿನ ಮನೆ ಮದ್ದು ಹೀಗಿದೆ. ಕೂದಲು ಸೊಂಪಾಗಿ ಬೆಳೆಯಲು ಈ ಮನೆ ಮದ್ದು ಉಪಯುಕ್ತವಾಗಿದೆ. ಮೆಂತೆಯ ಸೊಪ್ಪನ್ನು ಚೆನ್ನಾಗಿ ತೊಳೆದು ಅದನ್ನು ಎಳನೀರಿನೊಂದಿಗೆ ರುಬ್ಬಿಕೊಳ್ಳಿ. ನಂತರ ಈ ಪೇಸ್ಟನ್ನು ತಲೆಯ ಬುಡಕ್ಕೆ ಹಚ್ಚಿಕೊಳ್ಳಿ. ಅರ್ಧ ಗಂಟೆಯ ನಂತರ ಸ್ನಾನ ಮಾಡಿ. ಈ ರೀತಿ ವಾರಕ್ಕೆ ಒಮ್ಮೆ ಮಾಡಿದರೆ ತಲೆಗೂದಲು ಸೊಂಪಾಗಿ ಬೆಳೆಯುತ್ತದೆ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಶ್ರೀ ಶೀತಲಾಯೈ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ. ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ವಂದೇಹಂ ಶೀತಲಾಂ ದೇವೀಂ ಸರ್ವರೋಗಭಯಾಪಹಂ ತ್ವಮೇಕಾಂ ಶೀತಲೇ ಧಾತ್ರೀಂ ನಾನ್ಯಾಂ ಪಶ್ಯಾಮಿ ದೇವತಾಂ. ವಂದೇಹಂ ಶೀತಲಾಂ ದೇವೀಂ ಸರ್ವರೋಗಭಯಾಪಹಂ ತ್ವಮೇಕಾಂ ಶೀತಲೇ ಧಾತ್ರೀಂ ನಾನ್ಯಾಂ ಪಶ್ಯಾಮಿ ದೇವತಾಂ. ವಂದೇಹಂ ಶೀತಲಾಂ ದೇವೀಂ ಸರ್ವರೋಗಭಯಾಪಹಂ ತ್ವಮೇಕಾಂ ಶೀತಲೇ ಧಾತ್ರೀಂ ನಾನ್ಯಾಂ ಪಶ್ಯಾಮಿ ದೇವತಾಂ. ವಂದೇಹಂ ಶೀತಲಾಂ ದೇವೀಂ ಸರ್ವರೋಗಭಯಾಪಹಂ ತ್ವಮೇಕಾಂ ಶೀತಲೇ ಧಾತ್ರೀಂ ನಾನ್ಯಾಂ ಪಶ್ಯಾಮಿ ದೇವತಾಂ. ವಂದೇಹಂ ಶೀತಲಾಂ ದೇವೀಂ ಸರ್ವರೋಗಭಯಾಪಹಂ ತ್ವಮೇಕಾಂ ಶೀತಲೇ ಧಾತ್ರೀಂ ನಾನ್ಯಾಂ ಪಶ್ಯಾಮಿ ದೇವತಾಂ. ವಂದೇಹಂ ಶೀತಲಾಂ ದೇವೀಂ ಸರ್ವರೋಗಭಯಾಪಹಂ ತ್ವಮೇಕಾಂ ಶೀತಲೇ ಧಾತ್ರೀಂ ನಾನ್ಯಾಂ ಪಶ್ಯಾಮಿ ದೇವತಾಂ. ವಂದೇಹಂ ಶೀತಲಾಂ ದೇವೀಂ ಸರ್ವರೋಗಭಯಾಪಹಂ ತ್ವಮೇಕಾಂ ಶೀತಲೇ ಧಾತ್ರೀಂ ನಾನ್ಯಾಂ ಪಶ್ಯಾಮಿ ದೇವತಾಂ. ವಂದೇಹಂ ಶೀತಲಾಂ ದೇವೀಂ ಸರ್ವರೋಗಭಯಾಪಹಂ ತ್ವಮೇಕಾಂ ಶೀತಲೇ ಧಾತ್ರೀಂ ನಾನ್ಯಾಂ ಪಶ್ಯಾಮಿ ದೇವತಾಂ. ವಂದೇಹಂ ಶೀತಲಾಂ ದೇವೀಂ ಸರ್ವರೋಗಭಯಾಪಹಂ ತ್ವಮೇಕಾಂ ಶೀತಲೇ ಧಾತ್ರೀಂ ನಾನ್ಯಾಂ ಪಶ್ಯಾಮಿ ದೇವತಾಂ. ವಂದೇಹಂ ಶೀತಲಾಂ ದೇವೀಂ ಸರ್ವರೋಗಭಯಾಪಹಂ ತ್ವಮೇಕಾಂ ಶೀತಲೇ ಧಾತ್ರೀಂ ನಾನ್ಯಾಂ ಪಶ್ಯಾಮಿ ದೇವತಾಂ.
वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम्
त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम्
वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम्
त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम्
वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम् त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम् वन्देऽहं शीतलां देवीं सर्वरोगभयापहम्
त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवताम्